उपस्थितो अस्ति अस्माकं सहयोगिना सुरेश शर्मणा सह प्रयागराजस्थ केन्द्रीय संस्कृत विश्वविद्यालयस्य सहायकाचार्यः डॉक्टर अंकित मिश्रः। अहो मन्येऽहं यत् मिश्रमहाभागस्य प्रेरकानि वचनानि श्रुत्वा सर्वे श्रोतारः निश्चयमेव आप्लाविताः भविष्यन्ति। काव्यशास्त्र विनोदेन कालो गच्छति धीमतां व्यसनेन मूर्खाणां निद्रया कलहेन वा। प्रियाः सुरभारती समुपासकाः श्रोतारः मित्राणि, अतीव हर्षस्य विषयः यत् आकाशवाण्याम् अस्माभिः सह काव्यशास्त्र विषयक संवादाय अद्य विराजन्ते प्रयागराजस्थे गंगानाथ झा परिसरीय केन्द्रीय संस्कृत विश्वविद्यालये सहायकाचार्यः डॉक्टर अंकित मिश्रः महोदयानां हर्षातिरेकाभिनन्दनवचोभिः आकाशवाणी पक्षतः अहं सुरेश चंद्र शर्मा हार्दिकम् अभिनन्दनं स्वागतं च वर्तामहे। धन्यवादाः महोदयाः, भवद्भिः आमन्त्री अतः मया अत्र आगामि। धन्यवादाः। मान्यवर्याः, काव्यशास्त्र सम्बद्ध संवादे सर्वप्रथमः प्रश्नः यत् संस्कृत काव्यशास्त्रस्य प्राचीनतमं नाम किम् इत्येतद् विषये ज्ञातुमुत्सुकाः श्रोतारः। भवद्भिः उत्तमः प्रश्नः अकारि। संस्कृत भाषायां संस्कृत काव्यशास्त्रस्य प्राचीनतमं नाम काव्यालङ्कार एवास्ति। यस्मिन् शास्त्रे अस्य सौन्दर्यस्य पर्यालोचनं क्रियते तत् शास्त्रं काव्यशास्त्रम् इत्यभिधीयते। काव्यशास्त्रस्य आदिमे काले एतस्मै काव्यालङ्कार शब्दस्य प्रयोगः क्रियते स्म। एतस्मादेव हेतोः काव्यशास्त्रस्य आदियुगस्य सर्वे आचार्याः स्वग्रन्थानां नामानि काव्यालङ्कार इत्यकार्षुः। अलङ्कारशास्त्रस्य प्रख्यात आचार्यो भामः स्वग्रन्थस्य नाम काव्यालङ्कार इत्यकार्षीत्। रुद्रटोऽपि स्वकाव्यशास्त्र विवेचनात्मकस्य ग्रन्थस्य नाम काव्यालङ्कार सारसंग्रहः इत्यकरोत्। रुद्रटस्यापि काव्यशास्त्र विषयकस्य ग्रन्थस्य नाम काव्यालङ्कार एवास्ति। काव्यशास्त्रमिदं सोत्पत्ति समयादेव नितरां लोकप्रियतां गतं, तस्मादेतत् काव्यालङ्कार, काव्यशास्त्र, क्रियाकल्प, साहित्य विद्यालङ्कार शास्त्र, साहित्य शास्त्रादि कतिपय नामभिः ससम्मानं सानुरागं च समादृतम् अभूत्। काव्यशास्त्रस्यानेक स्वकीय विशिष्टताः विलोक्यैव राजशेखरः शास्त्रमिदं वेदाङ्गमिव मन्यते। स ब्रूते उपकारकत्वात् अलङ्कारः सप्तमम् अङ्गमिति। ऋते च तत्स्वरूप परिज्ञानादेवार्था नवगतिः। सकाव्यशास्त्र शिक्षां स्वतंत्र विद्यामेव न मन्यते, अपितु तर्कत्रयी वार्ता दण्डनीति नामधेयानां चतस्रीणामपि विद्यानां निष्यन्दमम् अवगच्छति। स्वकीयानां काव्यमीमांसायां लिखति सः पंचमी साहित्य विद्या इति याया वरीयाः। सा हि चतस्रीणामपि विद्यानां निस्यन्दः। एवमेव संस्कृत काव्यशास्त्रस्य प्राचीनतमं नाम काव्यालङ्कार एवास्ति। ओहो, सम्यक् ख्यापितं भवद्भिः। सम्प्रति प्रश्नः यत् यथा सर्वे जानन्ति यत् संस्कृत काव्यशास्त्रे पण्डितराज जगन्नाथस्य नाम बहु प्रसिद्धम्, अतः एतेषाम् आचार्याणां परिचयं वयं ज्ञातुमिच्छामः। उत्तमा जिज्ञासा। पंडितराज जगन्नाथः 17 ख्रीष्टाब्दस्य मध्यभागे तैलङ्गदेशे आधुनिक कर्णाटक प्रदेशे समुत्पत्तिं लेभे। अयमान्ध्र वेगिनाडि परिवारस्य तैलङ्गो ब्राह्मणः आसीत्। अस्य पितुर्नाम पेरुभट्टोऽथवा पैरम्भट्टः आसीत्। अस्य मातुर्नाम लक्ष्मीदेव्यासीत्। अस्य पिता पेरुभट्टः वेदांत शास्त्रस्य अध्ययनं ज्ञानेन्द्र भिक्षोः सविधे, न्यायवैशेषिकयोः अध्ययनं महेन्द्र पण्डितस्य सविधे, पूर्वमीमांसायाः खण्डदेवस्य सविधे, व्याकरणस्य च अध्ययनं शेषवीरेश्वरस्य सविधे करोति स्म। एतेषां सर्वेषां विषयाणाम् अध्ययनं पण्डितराजः स्वपितुः सविधे, स्वपितुः गुरोः वीरेश्वरस्य च सविधे अकार्षीत्। तैलङ्गदेशावयवमुन गुण्डाभिध ग्रामवासी वे जनिति जातीयो जगन्नाथो गोदावरी मण्डलस्य भूषणम् आसीत्। तस्याभिजनं नाम उपदृष्टा इत्यासीत्। काव्यशास्त्रे पण्डितराज जगन्नाथस्य सर्वापेक्षया
अधिका प्रख्यातिः आस्ति। जगन्नाथ दिल्लीश्वरस्य भारतीय यवन शासकस्य शाहजहां नामकस्य सभायाम् आसीत्। शाहजहां नृपतेः पुत्रो दारासिकोहास्य पोषकः आसीत्। श्रूयते दिल्ल्याः शाहजहां भारत सम्राजा स्वकीय ज्येष्ठात्मजस्य दारासिकोहस्य संस्कृताध्यापनाय निमन्त्रितः। तदर्थं तत्र गतवान् अयं जगन्नाथः। अस्य प्रकर्ष पाण्डित्येन तुष्टो भूत्वा सम्राट् एनं पण्डितराज इत्युपाधिदानेन विभूषयामास। युवावस्थायां दिल्लीपतिरेवाश्रये जीवनं व्यतीत्यान्ते मधुपूर्व्याम् इत्युक्ते मथुरायां स्वकीयां वसतिम् अलङ्करोदयं पण्डितराजः। एवमेव पण्डितराज जगन्नाथस्य परिचयः। सम्यक् महोदयाः, सम्प्रति प्रश्नाः यत् पण्डितराज जगन्नाथस्य प्रसिद्धाः ग्रन्थाः के सन्ति, तेषां प्रसिद्धग्रन्थानां विषये कृपया ज्ञापयन्तु। साधु, पण्डितराजस्य बहवः ग्रन्थाः वर्तन्ते। तेषु सन्ति गंगालहरी 52 पद्यबद्धा गंगास्तुतिः, सुधालहरी 32 पद्यात्मिका सूर्यस्तुतिः, अमृतलहरी 11 श्लोकमिता यमुना प्रशस्ति, करुणालहरी 64 श्लोकमिता विष्णुस्तुतिः, लक्ष्मीलहरी 41 पद्यात्मिका लक्ष्मीस्तुतिः, यमुना वर्णन चंपूः नाम व्याख्यात विषया, आसभ विलासः आसफ खां महोदयस्य प्रशस्तिः, प्राणाभरणं कामरूपाधीशस्य प्राणनारायणस्य प्रशस्तिः, जगदाभरणं उदयपुराधीश राजा कर्णसिंह सूनोर जगतसिंहस्य प्रशस्तिः, चित्रमीमांसा खण्डनम् अप्पय दीक्षितस्य चित्रमीमांसा ग्रन्थस्य आलोचना, मनोरमा कुचमर्दनम् सिद्धान्त कौमुदी टीकाया मनोरमायाः खण्डनम्, भामिनी विलासः कविता संग्रह, रसगंगाधर अपूर्णः अति प्रौढ़ः अलंकार शास्त्रीय ग्रंथः। दिल्ली निवास समय एव ही जगदाभरणा नामिकां प्रशस्तिपरक ग्रंथं तथा आसफ विलास नामिकाम् अपि दारासभासद नवाब आसफ खान नाम्नश्च प्रशस्तिम् उपनिबद्धवानयं पण्डितराजः जगन्नाथः। अयं हि विद्वान् यत्र तत्र काव्य प्रकाशादि प्रमुख ग्रन्थानाम् अति विशिष्ट भाषया खण्डनं चकार। किंच कुवलयानंद चित्रमीमांसादि कर्तुः अप्पय दीक्षितस्य तु जातिगतं वैमनस्यमाधाय प्रतिपदं खण्डनं चकार पूर्ण पाण्डित्य गर्वेण। यच्चकार कुचमर्दनीं कृत्वा भट्टोज दीक्षित मनोरमां खण्डनं तत्तु प्रक्रिया प्रकाश कर्तुः वीरेश्वर गुरोर मनोरमायां खण्डनं दृष्ट्यैव। एवमेव पण्डितराजस्य जगन्नाथस्य प्रमुखाः ग्रन्थाः। मान्यवर्याः, संवाद प्रभागस्य अन्तिमे अंशे अस्माकं श्रोतारः पण्डितराज जगन्नाथस्य कालखण्ड विषये ज्ञातुमिच्छन्ति, कृपया ज्ञापयन्तु। उत्तमम्। पण्डितराजस्य जगन्नाथस्य कालः भारतवर्षस्य सम्राजः शाहजहां तथास्य ज्येष्ठपुत्रः दारासिकोहस्य च समसामयिकत्वात् पण्डितराजस्य जगन्नाथस्य समयोऽपि सम्यक्तया निश्चेतुं शक्यः। शाहजहां भारतस्य मुगल सम्राट् आसीत्। प्रचंड पांडित्य समन्विते स्वकीये रसगंगाधरे शाहजहां सम्राजः प्रशंसायां पद्यमेकं प्रदत्तमेभिः तद्यथा भूमिनाथ शाहाबुद्दीन भवतः तुल्यो गुणानां गणैः रेतद्भूत भव प्रपंच विषये नास्तीति किं ब्रूमहे धाता नूतन कारणैर्यदि पुनः सृष्टिं नवां भावयेत् न स्यादेव तथापि तावकतला लेशं दधानो नरः। अपि च दारासिकोहस्य प्रशंसायाम् येषां जगदाभरण नामकं काव्यमेवास्ति। शाहजहां सम्राजः परिपन्नायकस्य नवाब आसफा खां इत्यस्य आश्रयेऽपि कतिचित् दिनानि व्यतीतानि।
अस्य नायकस्य अवसानः 1641 ईस्वीये काले अभूत्। तद्दुःखे दुःखितोऽयं पण्डितराजः जगन्नाथः आसवविलास नामकः ग्रन्थो लिखत्। अतः पण्डितराज जगन्नाथस्य कालः 17 शताब्द्या मध्यभागः सिद्ध्यति। एवमेव पण्डितराजस्य जगन्नाथस्य कालः। महोदयाः, काव्यशास्त्र विषयक संवादे भवद्भिः ख्यापितैः शास्त्र विद्वद्वचोभिः वयम् अनुगृहीताः। भवता संवादाय अत्र स्वीय बहुमूल्य समयः कल्पितः। पौनः पुन्येन भवद्भ्यः हार्दाः धन्यवादाः, सादरं प्रणामाः, नमो नमः। जयतु भारतम्, जयतु संस्कृतम्। गृहीतोऽस्मि। कार्यक्रमस्य संयोजकेभ्यः डॉक्टर सुरेश चंद्र शर्मा महोदयेभ्यः धन्यवादाः। यतोहि मह्यं वार्तायाः कृते अवसरः प्रदायि आकाशवाणीं प्रति अन्ये च कार्यकर्तृभ्यः धन्यता वचांसि व्याहरामि। जयतु संस्कृतं, जयतु भारतम्। अयि श्रोतारः, आगच्छन्तु संस्कृत दिग्दर्शन प्रभागे, यत्